नमस्ते प्रियमित्राणि, अद्य वयं सप्तमकक्षायाः द्वितीयं पाठं पठामः. नमस्ते डियर फ्रेंड्स. टुडे वी आर स्टडीइंग द सेकेंड लेसन ऑफ 7th क्लास. इयम् एका कथा वर्तते. डियर फ्रेंड्स, दिस इज अ स्टोरी. कथायाः नाम दुर्बुद्धिः विनश्यति. नेम ऑफ द स्टोरी दुर्बुद्धिः विनश्यति. फूलिश वन विल डाई. द्वितीयः पाठः दुर्बुद्धिः विनश्यति. अस्ति मगधदेशे फुल्लोत्पल नाम सरः. तत्र सङ्कटविकटौ हंसौ निवसतः. कम्बुग्रीवनामकः तयोः मित्रम् एकः कूर्मः अपि तत्रैव प्रतिवसति स्म. छात्राः श्रद्धां कुर्वन्तु. अहम् अस्य अर्थम् आङ्ग्लेये वदामि. स्टूडेंट्स, लिसन् हियर्. ऐ एम् टेलिङ्ग् इट्स् मीनिङ्ग् इन् इङ्ग्लिश्. अस्ति मगधदेशे फुल्लोत्पल नाम सरः. इन् मगध किङ्ग्डम् देर् हेव् ए पोण्ड् नेम्ड् फुल्लोत्पला. तत्र सङ्कटविकटौ हंसौ निवसतः. टु स्वान्स् नेम्ड् Sankata and Vikata are living there. कम्बुग्रीवनामकः तयोः मित्रम् एकः कूर्मः अपि तत्रैव प्रतिवसति स्म. Their friend, a tortoise named Kambugriva, also living in that pond. अग्रिमभागं पश्यतु. See the next passage. अथ एकदा धीवराः तत्र आगच्छन्. ते अकथयन्, वयं श्वः मत्स्यकूर्मादीन् मारयिष्यामः. एतत् श्रुत्वा कूर्मः अवदत्, मित्रे, किं युवाभ्यां धीवराणां वार्ता श्रुता? अधुना किम् अहं करोमि? हंसो अवदत्, प्रातः यदुचितं तत् कर्तव्यं. कूर्मः अवदत्, मैवं. तद् यथा अहम् अन्यं हृदं गच्छामि तथा गुरुतम्. हंसो अवदत्, आवां किं करवाव? कूर्मः अवदत्, अहं युवाभ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि. स्टूडेंट्स, प्लीज लिसन्. ऐ एम् टेलिङ्ग् इट्स् मीनिङ्ग्. अथ एकदा धीवराः तत्र आगच्छन्. वन्स् ए फ्यू फिशर्मेन् केम् टु दट् प्लेस्. ते अकथयन्, वयं श्वः मत्स्यकूर्मादीन् मारयिष्यामः. They said, we shall kill the fishes tortoise of this pond tomorrow. एतत् श्रुत्वा कूर्मः अवदत्, मित्रे, किं युवाभ्यां धीवराणां वार्ता श्रुता? अधुना अहं किं करोमि? Having heard this, the tortoise said, O friends, have you too heard the fisherman's conversation? What should I do? हंसौ अवदत्, प्रातः यदुचितं तत् कर्तव्यम्. The two swans said, whatever is appropriate should be done at tomorrow morning. कूर्मः अवदत्, मैवं. तद् यथाहम् अन्यं हृदं गच्छामि तथा कुरुतम्. The tortoise said, not like this. Do something so that I move to a different pond. हंसौ अवदत्, आवां किं करवाव? The two swans asked, what can we do? कूर्मः अवदत्, अहं युवाभ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि. The tortoise said, I wish to reach some other place through the aerial route with you both. अग्रिमभागं पश्यामः. See the next passage. हंसौ अवदत्, अत्र कः उपायः? कच्छपः वदति, युवां काष्ठदण्डम् एकं चञ्च्वा धारयताम्. अहं काष्ठदण्डमध्ये अवलम्ब्य युवयोः पक्षबलेन सुखेन गमिष्यामि. हंसो अकथयत्, सम्भवति एष उपायः, किन्तु अत्र एकः अपायोऽपि वर्तते. आवाभ्यां नीयमानं त्वम् अवलोक्य जनाः किञ्चित् वदिष्यन्ति एव. यदि त्वमुत्तरं दास्यसि तदा एव मरणं निश्चितम्. अतः
त्वम् अत्रैव वस। तत् श्रुत्वा क्रुद्धः कूर्मः अवदत्, किमहं मूर्खः? उत्तरं न दास्यामि, किञ्चिदपि न वदिष्यामि, अतः अहं यथा वदामि तथा युवां कुरुतम्। मित्राणि, अहमस्य अर्थम् आङ्ग्ले वदामि, सम्यक् शृण्वन्तु। हंसौ अवदताम्, अत्र कः उपायः? The two swans enquired, what is the solution for this? कच्छपः वदति, युवां काष्ठदण्डम् एकं चञ्च्वा धारयताम्, अहं काष्ठदण्डमध्ये अवलम्ब्य युवयोः पक्षबलेन सुखेन गमिष्यामि। The tortoise replied, you two hold a stick between your beaks. I shall hold on the middle of the stick and easily move by power of your wings. हंसौ अकथयताम्, सम्भवति एष उपायः, किन्तु अत्र एकः अपायोऽपि वर्तते। The two swans said, this trick is possible, but there also exists a certain risk in it. आवाभ्यां नीयमानं त्वम् अवलोक्य जनाः किञ्चित् वदिष्यन्ति एव। The public is bound to talk when they see you being taken by both of us in the manner. यदि त्वम् उत्तरं दास्यसि तदा तव मरणं निश्चितम्। If you respond them, your death is certain. अतः त्वम् अत्रैव वस। So you stay here itself. That's better. तत् श्रुत्वा क्रुद्धः कूर्मः अवदत्, किमहं मूर्खः? उत्तरं न दास्यामि, किञ्चिदपि न वदिष्यामि, अतः यथा अहं वदामि तथा युवां कुरुतम्। Having heard that, angry tortoise replied, am I fool? I shall not answer and speak even a little. Therefore, do as I tell you. प्रियमित्राणि, सम्यक् शृण्वन्तु। अहम् एकवारमपि कथां पठामि। दुर्बुद्धिः विनश्यति। अस्ति मगधदेशे फुल्लोत्पलनाम सरः। तत्र सङ्कटविकटौ हंसौ निवसतः। कम्बुग्रीवनामकः तयोः मित्रम् एकः कूर्मः अपि तत्रैव प्रतिवसति स्म। अथ एकदा धीवराः तत्र आगच्छन् ते अकथयन्, वयं श्वः मत्स्यकूर्मादीन् मारयिष्यामः। तच्छ्रुत्वा कूर्मः अवदत्, मित्रे, किं युवाभ्यां धीवराणां वार्ता श्रुता? अधुना किमहं करोमि? हंसौ अवदताम्, प्रातः यदुचितं तत् कर्तव्यम्। कूर्मः अवदत्, मैवं यद् यथाहम् अन्यं हृदं गच्छामि तथा कुरुतम्। हंसौ अवदताम्, आवां किं करवावा? कूर्मः अवदत्, अहं युवाभ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि। हंसौ अवदताम्, अत्र कः उपायः? कच्छपः वदति, युवां काष्ठदण्डम् एकं चञ्च्वा धारयताम्, अहं काष्ठदण्डमध्ये अवलम्ब्य युवयोः पक्षबलेन सुखेन गमिष्यामि। हंसौ अकथयताम्, सम्भवति एष उपायः, परन्तु अत्र एकः अपायोऽपि वर्तते। आवाभ्यां नीयमानं त्वमवलोक्य जनाः किञ्चित् वदिष्यन्ति एव। यदि त्वमुत्तरं दास्यसि तदा तव मरणं निश्चितम्। अतः त्वम् अत्रैव वस। तच्छ्रुत्वा क्रुद्धः कूर्मः अवदत्, किमहं मूर्खः? उत्तरं न दास्यामि, किञ्चिदपि न वदिष्यामि, अतः अहं यथा वदामि तथा युवां कुरुतम्। प्रियमित्राणि, कथायाः शिष्टं भागम् अग्रिमवर्गे पठामः। Dear friends, we will discuss the next portion of this story in the next class. सर्वेभ्यः धन्यवादाः।